श्रीगुरुभ्यो नमः। हरिः ओं श्री गणेशाय नमः। श्रीमात्रे नमः। ओं लब्धरुद्ध्यै नमः। श्रीमद्देवी भागवत महापुराण மூலபாராயணம் ஸ்கந்தம் 3 அத்தியாயம் 8 சத்வ ரஜ தமோ குணங்கள். ओम नमः चंडिकायै। ब्रह्मोवाच सर्गोऽयं कथितस्तात यत्पृष्टोऽहं त्वयाधुना गुणानां रूपसंस्थां वै शृणुष्वैकाग्रमानसः। सत्त्वं प्रीत्यात्मकं ज्ञेयं सुखात् प्रीतिसमुद्भवः। आर्जवं च तथा सत्यं शौचं श्रद्धा क्षमा धृतिः अनुकम्पा तथा लज्जा शान्ति सन्तोष एव च। एतैः सत्त्वप्रतीतिश्च जायते निश्चला सदा। श्वेतवर्णं तथा सत्वं धर्मे प्रीतिकरं सदा। सच्चरतद्दोत्पादकं नित्यमसच्चर तत्रद्धानिवारकम्। सात्विकी राजसौ चैव तामसी च तथा परा। श्रद्धा तु त्रिविधा प्रोक्ता मुनिभिस्तत्त्वदर्शिभिः। रक्तवर्णं रजप्रोक्तम् अतिप्रीतिकरमद्भुतम्। अप्रीतिर्दुःखयोगत्वात् भवत्येव सुनिश्चिता। द्वेषोत तथा द्रोहा मत्सरस्तम्भ एव च। उत्कण्ठा च तथा निद्रा। श्रद्धा तत्र सा राजसी। मानो मदस्तथा गर्वो रजसा किल जायते। प्रत्येतव्यं रजस्वेतैः लक्षणैश्च विचक्षणैः। कृष्णवर्णं तमप्रोक्तं मोहनं च विषादकृत्। आलस्यं च तथा ज्ञानं निद्रा दैन्यं भयं तथा। प्रत्येतव्यं तमस्वेतैः लक्षणैः सर्वथा बुधैः। तामस्या श्रद्धया युक्तं परतापोपपादकं। सत्वं प्रकाशयितव्यं नियन्तव्यं रजः सदा। संहर्तव्यं तमः कामं जनेन शुभमिच्छता। अन्योन्याभिभवात् चैते वृद्ध्यन्ति परस्परं तथान्योन्याश्रया सर्वे न तिष्ठन्ति निराश्रयाः। सत्वं न केवलं क्वापि न रजो न तपस्तथा। मिलिताश्च सदा सर्वे तेनान्योन्याश्रया स्मृताः। अन्योन्यमिथुनाश्चैव विस्तारं कथयाम्यहं। शृणु नारद यज्ञात्वा मुच्यते। श्रवणात् दर्शनाच्चैव सपद्यैव महामते। संस्कारानुभवाच्चैव परिज्ञातं न जायते। श्रुतं तीर्थं पवित्रं च श्रद्धोत्पन्ना न राजसी। निर्गतस्तत्र तीर्थे वैदृष्टं चैव यथा श्रुतं। स्नातस्तत्र कृतं कृत्यं दत्तं दानं च राजसं। स्थितस्तत्र कियत्कालं रजो गुणसमावृतः। रागद्वेषान्न निर्मुक्तः कामक्रोधसमावृतः। पुनरेव गृहं प्राप्तो यथा पूर्वं तथा स्थितः। श्रुतं च नानुभूतं वै तेन तीर्थं मुनीश्वर। न प्राप्तं च बलं यस्मात् श्रुतं विद्या। पापदेहविकाराः ये कामक्रोधादयः परे। लोभो मोहः तथा कृष्णा द्वेषो रागस्तथा मतः। असूयेक्षा क्षमा शान्तिः पापान्येतानि नारद। न निर्गतानि देहात् तु तावत् पापयुतो नरः। कृते तीर्थे यदैतानि देहान् निर्गतानि चेत् निष्फलश्रम एवैकः। कर्षकस्य यथा तथा श्रमेण पीडितं क्षेत्रं कृष्टा भूमि सुदुर्घटा। उक्तं बीजं महार्घं च हिता वृत्तिरुता हृता। अहोरात्रं परिक्लिष्टो रक्षणार्थं बलोत्सुकः। काल सत्वं समुत्कटं जातं प्रवृद्धं शास्त्रदर्शनात्। वैराग्यं तत्फलं जातं तामसोऽर्थ
तेषु नारद प्रसह्याभिभवत्येव तद्रजस्तमसोभे रजसमुत्कटं जातं प्रवृद्धं लोपयोगतः तथापि भवत्येव तमसत्त्वे तथा उभे तमस्ततोत्कटं भूत्वा प्रवृद्धं मोहयोगतः तत्सत्त्वरजसी शोभे सङ्गम्याभिभवत्यपि विस्तरं कथयां यद्य यथाभिभवतीति वै यथा सत्त्वं प्रवृत्तं वै मतिर्धर्मे स्थिता तथा न चिन्तयति बाह्यार्थं रजस्तमसमुद् सात्विकेष्वेव भोगेषु कामं वै कुरुते तदा राजसेषु न मोक्षार्थं तामसेषु पुनः कुतः एवं जित्वा रजः पूर्वं ततश्च तमसो जयः सत्त्वं च केवलं पुत्र तदा भवति निर्मलं यदा रजः प्रवृत्तं वै त्यक्त्वा धर्मान् सनातनान् अन्यथा कुरुते धर्माच्चत्रतां प्राप्य तु राजसीं राजसादर्थसंवृद्धिः तथा भोगस्तु राजसः सत्त्वं विनिर्गतं तेन तमसश्चापि निग्रहः यथा तमो विवृत्तं स्याद् उत्कटं सम्बभूवः तदा वेद न विश्वासो धर्मशास्त्रे तथैव च श्रद्धां च तामसीं जित्वा सत्त्वं रजश्चैव क्रोधनो दुर्मतिः षटः वर्तते कामचारेण भावेषु विततेषु च एकं सत्त्वं न भवति रजश्चैकं तमस्तथा शतैवाश्रित्य वर्तन्ते गुणामिथुनधर्मिणः रजो विना न सत्त्वं स्याद् रजसत्त्वं विना क्वचित् तमो विना न चैवे ऐते वर्तन्ते पुरुषशव तमस्ताभ्यां विहीनं तु केवलं न कथाचन सर्वे मिथुनधर्माणो गुणाकार्यान्तरेषु वै अन्योन्यसंश्रिताः सर्वे तिष्ठन्ति न वियोजिताः अन्योन्यजनकाश्चैव यतः प्रसवधर्मिणः सत्त्वं कदाचित् कदाचित् तमसत्त्व रजसि जनयत्युभे जनयन्त्येवमन्योन्यं मृत्पिण्डश्च घट्टं यथा बुद्धिस्तास्ते तु गुणाकामान् बोधयन्ति परस्परं देवदत्तविष्णुमित्र यज्ञदत्तादयो यथा स्त्रीपुरुषश्चैव मिथुनौ च परस्परं तथा गुणा समायान्ति युग्मभावं परस्परं रजसो मिथुने सत्त्वं सत्त्वस्य मिथुने रजः उभेते सत्त्वरजसि तमसो मिथुने विदुः नारद उवाच इत्येतत् कथितं पित्रा गुणरूपमनुत्तमं श्रुत्वाप्येतत् स एवाहं ततो पृच्छं पितामहम् इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे गुणानां रूपसंस्थानादिवर्णनं नाम अष्टमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।